ગણેશાય નમઃ સ્વાગત છે આપનું આપણી યુટ્યુબ ચેનલ સત્સંગ દર્શનમાં આજના વિડીયોમાં આપણે મા અન્નપૂર્ણાના એકસો આઠ નામના જાપ કરીશું મા અન્નપૂર્ણાના આ એકસો આઠ નામ ધનધાન્યની સમૃદ્ધિ આપનાર છે મા અન્નપૂર્ણાને પ્રસન્ન કરી મા અન્નપૂર્ણાની કૃપા વરસાવનાર છે આમ તોમાં અન્નપૂર્ણાની કૃપા મેળવવા આ નામ દરરોજ જપ કરવો જોઈએ પરંતુ દરરોજ શક્ય ન હોય તો અન્નપૂર્ણા વ્રતના એકવીસ દિવસ દરમિયાન આપ વ્રત કરતા હોવ કે ન કરતા હોવ આ પાઠ નિયમિત કરવા જોઈએ તો ચાલો શરૂ કરીએ માં અન્નપૂર્ણાના એકસો આઠ નામના જપ શ્રી અન્નપૂર્ણા અષ્ટોત્તર શતનામાવલી શ્રી ગણેશાય ના ओम अपूर्णा नमः, ओम शिवाय नमः, ओम दिव्य नमः, ओम भीमा नमः, ओम पुष्टये नमः, ओम सरस्वत नमः, ओम सर्वज्ञायै नमः ॐ पार्वत्यै नमः ॐ दुर्गायै नमः ॐ सर्वणायै नमः ॐ शिवल्लभाय नमः ॐ वेदविद्यायै नमः ॐ महाविद्यायै नमः ॐ विद्यादात्र्यै नमः ॐ विशारदाय नमः ॐ कुमार्यै नमः ॐ त्रिपुरायै नमः ॐ बालायै नमः ॐ लक्ष्म्यै नमः ॐ नमः ॐ नमः ॐ भवान्यै नमः ॐ विष्णुचनन्यै नमः ॐ ब्रह्मादिचनन्यै नमः ॐ गणेशचनन्यै नमः ॐ शक्त्यै नमः ॐ कुमारचनन्यै नमः ओम शुभाय नम ओगप्रद नम ओम भगवत नम ओं भक्ताभीष्ट प्रदि नम ओम पवरोगराय नम ओम पव्याय नम ओम शुभ्रयै नमः ओम परम मंगलायै नमः ओम भवान्यै नमः ओम चंचलायै नमः ओम गौर्यै नमः ओम चारु चंद्रकला विश्वमात्रे नम ओम विश्वमात्र नम ओम विलासिन्ये नम ओं विलासी नमः, नम कल्याण कल्याणा नम ओम रुद्राण्ये नमः ओम कमलासनाये नमः ओम शुभप्रदायै नमः ओम शुभवर्ताये नमः ओम वृतपीन पयोदरायै नमः ओम अम्बायै नमः ओम समूहरा मधन्ये नमः ओम ब्रुदन्ये नमः ओम सर्वमंगलाये नमः ओम विष्णु संवसेविताये नमः ओम सीताये नमः ओम ब्रह्माणीये नमः ॐ सूरसेविताय नमः ॐ परमानन्ददाय नमः ॐ शान्त्यै नमः ॐ परमानन्दरूपिण्यै नमः ॐ परमानन्दजनन्यै नमः ॐ परायै नमः ॐ आनन्दप्रदायिन्यै नमः ॐ परोपकारनीरतायै नमः ॐ परमायै नमः ॐ भक्तवत्सलायै नमः ॐ पूर्णचन्द्रादिभवदनाय नमः ॐ पूर्णचन्द्रनिपांशुकायै नमः ॐ सुपलक्षणसम्पन्नाय नमः ॐ सुपानन्दगुणारणवायै नमः ॐ सुप्सौभाग्यनिलयाय नमः ॐ शुभदायै नमः ॐ रतिप्रियायै नमः ॐ चण्डिकायै नमः ॐ चण्डमथन्यै नमः ॐ चण्डदर्पनिवारण्यै नमः ॐ मार्तण्डनयनाय नमः ॐ साध्व नमः ॐ चन्द्राग्निनयनाय नमः ॐ सत्यै नमः ॐ पुण्डरिकहराय नमः ॐ पूर्णायै नमः ॐ पूर्णदायै नमः ॐ पुण्यरूपिण्यै नमः ओम मायातितायै नमः ओम श्रेष्ठमायायै नमः ओम श्रेष्ठतर्मायै नमः ओम आत्मवन्दितायै नमः ओम अश्रुष्टायै नमः ओम संगरहितायै नमः ॐ सृष्टिहेतवे नमः ॐ कपर्दिन्यै नमः ॐ वृषारुढायै नमः ॐ शूलहस्तायै नमः ॐ स्थितिसंहारकारिण्यै नमः ॐ मन्दस्मितायै नमः स्कन्दमात्रे नमः ॐ शुद्धचित्ताय नमः ॐ मुनिस्तुतायै नमः ॐ महाभगवत्यै नमः ॐ दक्षायै नमः ॐ दक्षध्वरविनाशिन्यै नमः ॐ सर्वार्थदात्र्यै नमः ॐ सावित्र्यै नमः ॐ सदाशिवकुटुम्बिन्यै नमः ॐ नित्यसुन्दरसर्वाङ्ग्यै नमः ॐ सच्चिदानन्दलक्षणाय नमः શ્રી અન્નપૂર્ણા અષ્ટોતર શતનામાવલી સંપૂર્ણ બોલો અન્નપૂર્ણા માતની જય સનાતન ધર્મ સાથે સંકળાયેલ આવા જ જ્ઞાનસભર વિડીયો મેળવવા માટે અમારી આ ચેનલને સબસ્ક્રાઈબ કરો બેલ આઇકોન ઓન કરો જેથી તમને અમારા નવા વિડીયોની નોટિફિકેશન મળી રહે આજનો વિડીયો આપને ઉપયોગી લાગ્યો હોય તો વિડીયોને લાઇક કરો શેર કરો ફરી મળીશું નવા વિષય સાથે નવા વિડીયોમાં જય માનપૂર્ણા ધન્યવાદ